उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशं अक्षहन्तारं वन्दे लङ्काभयङ्करम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजाया आदाय तेनैव ददाह लङ्कां नमामि तां प्राञ्जलिराञ्जनेयम् अतुलितबलधामं स्वर्णशैलाभदेहम् दनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोष्पदीकृतवाराशिं मसकीकृतराक्षसां रामायणमहामाला रत्नं वन्दे अनिलात्मजौ यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। आञ्जनेयत्रिकालवन्दनं प्रातः स्मरामि हनुमन्ननन्तवीर्यं श्रीरामचन्द्रचरणाम्बुजचञ्चरीकं लङ्कापुरीदहन नन्दितदेववृन्दं सर्वार्धसिद्धिसदनं प्रदितप्रभावम् माध्यं नमामि वृजिनानवतारणैकाधारम् शरण्यमुदितानुपमप्रभावं सीतादिसिन्धु परिशोषणकर्मदक्षं वन्दारुकल्पतरुं अव्ययम् आञ्जनेयं सायं भजामि शरणोपस्मृताखिलार्ती पुञ्जप्रणाशनविधौ प्रदति प्रतापं
अक्षान्तकं सकलराक्षसवंशधूमकेतुं प्रमोदितविदेहसुतं दयाळुम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशं अक्षहन्तारं वन्दे लङ्काभयङ्करम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजाया आदाय तेनैव ददाह लङ्कां नमामि तां प्राञ्जलिराञ्जनेयम् अतुलितबलधामं स्वर्णशैलाभदेहं दनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोष्पदीकृतवाराशिं मसकीकृतराक्षसां रामायणमहामाला रत्नं वन्दे अनिलात्मजौ यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। आञ्जनेयत्रिकालवन्दनं प्रातः स्मरामि हनुमन्ननन्तवीर्यं श्रीरामचन्द्रचरणाम्बुजचञ्चरीकं लङ्कापुरीदहन नन्दितदेववृन्दं सर्वार्धसिद्धिसदनं प्रदितप्रभावम् माध्यं नमामि वृजिनानवतारणैकाधारम् शरण्यमुदितानुपमप्रभावं सीतादिसिन्धु परिशोषणकर्मदक्षं वन्दारुकल्पतरुं
अव्ययं आञ्जनेयं सायं भजामि शरणोपस्मृताखिलार्ती पुञ्जप्रणाशनविधौ प्रदति प्रतापम् अक्षान्तकं सकलराक्षसवंशधूमकेतुं प्रमोदितविदेहसुतं दयाळुम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशं अक्षहन्तारं वन्दे लङ्काभयङ्करम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजाया आदाय तेनैव ददाह लङ्कां नमामि तां प्राञ्जलिराञ्जनेयम् अतुलितबलधामं स्वर्णशैलाभदेहं दनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोष्पदीकृतवाराशिं मसकीकृतराक्षसां रामायणमहामाला रत्नं वन्दे अनिलात्मजौ यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। आञ्जनेयत्रिकालवन्दनं प्रातः स्मरामि हनुमन्ननन्तवीर्यं श्रीरामचन्द्रचरणाम्बुजचञ्चरीकं लङ्कापुरीदहन नन्दितदेववृन्दं सर्वार्धसिद्धिसदनं प्रदितप्रभावं
माध्यं नमामि वृजिनानवतारणैकाधारम् शरण्यमुदितानुपमप्रभावं सीतादिसिन्धु परिशोषणकर्मदक्षं वन्दारुकल्पतरुं अव्ययं आञ्जनेयं सायं भजामि शरणोपस्मृताखिलार्ती पुञ्जप्रणाशनविधौ प्रदति प्रतापम् अक्षान्तकं सकलराक्षसवंशधूमकेतुं प्रमोदितविदेहसुतं दयाळुम् उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशं अक्षहन्तारं वन्दे लङ्काभयङ्करम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजाया आदाय तेनैव ददाह लङ्कां नमामि तां प्राञ्जलिराञ्जनेयम् अतुलितबलधामं स्वर्णशैलाभदेहं दनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोष्पदीकृतवाराशिं मशकीकृतराक्षसां रामायणमहामाला रत्नं वन्दे अनिलात्मजौ यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। आञ्जनेयत्रिकालवन्दनं प्रातः स्मरामि हनुमन्ननन्तवीर्यं
శ్రీరామచంద్రచరణాంబుజ చంచరీకం లంకాపురీ దహన నందిత దేవవృందం సర్వార్థ సిద్ధి సదనం ప్రదిత ప్రభావం మాధ్యం నమామి వృజినానవ తారణైకాధారం శరణ్యముదితానుపమ ప్రభావం సీతాది సింధు పరిశోషణ కర్మదక్షం వందారు కల్పతరుం అవ్యయం ఆంజనేయం సాయం భజామి శరణోపస్మృతాఖిలార్తి పుంజ ప్రణాశన విధౌ ప్రదతి ప్రతాపం అక్షాంతకం సకల రాక్షస వంశధూమకేతుం ప్రమోదిత విదేహసుతం దయాళుం इति श्री आंजनेय ध्यान गायत्री त्रिकालवंदनम संपूर्णम्।